श्रीगणेशाय नमः। अथ श्री लक्ष्मीनारायण कवचम्। श्रीभैरव उवाच। अधुना देवि वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमास्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादीश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। विनियोगः। ॐ अस्य श्री लक्ष्मीनारायण कवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्री लक्ष्मीनारायण देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानं। पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौ नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौ लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लंक्षः पादौ सदा पातु मूलं लक्ष्मीसहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्यां ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसे हसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येन् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमां गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म। गोपनीयं स्वयोनिवत् श्रीलक्ष्मीनारायणार्पणमस्तु। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौ नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौ लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्याम् ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रेऽव्यात् प्रभातेऽव्यात्त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्यसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसि ह्यसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं। सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येन् लक्ष्मीनारायणं सुधिः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमां गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीलक्ष्मीनारायणार्पणमस्तु। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौः नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौः लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्याम् ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रेऽव्यात् प्रभातेऽव्यात्त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्यसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसि ह्यसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती। विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचीनपदस्थाय दातव्यं कवचोत्तमां गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियां वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीलक्ष्मीनारायणार्पणमस्तु। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौः नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौः लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्याम् ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रेऽव्यात् प्रभातेऽव्यात्त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्यसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसि ह्यसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येन् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमां गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीलक्ष्मीनारायणार्पणमस्तु। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौः नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौः लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्याम् ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्यसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसि ह्यसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येन् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती। विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम्। अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमां गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीलक्ष्मीनारायणार्पणमस्तु। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौः नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौः लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्याम् ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्यसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसि हसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येन् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमां गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीलक्ष्मीनारायणार्पणमस्तु। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौः नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौः लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्याम् ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्यसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसि ह्यसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमां। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीलक्ष्मीनारायणार्पणमस्तु। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौः नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौः लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्याम् ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रेऽव्यात् प्रभातेऽव्यात्त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसंकटे। ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसे ह्यसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमां गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीलक्ष्मीनारायणार्पणमस्तु। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौः नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौ लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्याम् ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रेऽव्यात् प्रभातेऽव्यात्त्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्यसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसि ह्यसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमां। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीलक्ष्मीनारायणार्पणमस्तु। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौः नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौः लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौः लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्याम् ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्सौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसि ह्यसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येन् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती। विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचीनपदस्थाय दातव्यं कवचोत्तमां। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीलक्ष्मीनारायणार्पणमस्तु। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहां। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। ह्यसौः नेत्रे वताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। आं आं ईं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं ह्यसौ लक्ष्मी नृसिंहकः। ॐ ॐ अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे ह्यसौ लक्ष्मी गदाधरः। शं शं सं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं क्षः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। अं यं अणं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वहनिर्वहनौ सदावतु। यमो मां दक्षिणे पातु नैरऋत्यां निरऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायात् ऐशान्याम् ईश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीशाः परमार्थदाः। अनन्तः पात्वधो नित्यम् ऊर्ध्वे ब्रह्मावताश्च मां। दश दिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोर्धरात्रे व्यात् प्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवादे शत्रुसङ्कटे। ॐ ह्रीं ह्यसौ ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं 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 ह्यः ह्या ह्यसौ ह्यसि ह्यसौ वहनेर्वतान् माधवः। ह्रीं ह्रीं जलपर्वताग्निभयतः पायात् अनन्तो विभुः। श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशवारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येत् लक्ष्मीनारायणं सुधिः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेत् आत्मचिन्तकः आनन्दपूरितस्तूर्णं लभेत् मोक्षं स साधकः। गन्धाष्टकेन विलिखेत् रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेत् गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बध्नीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्षपुरश्चर्या फलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्य यस्य पार्वती। विनानेन न सिद्धि स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचेलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचीनपदस्थाय दातव्यं कवचोत्तमां। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीलक्ष्मीनारायणार्पणमस्तु।